My name is Maptika. My mother name is Madhavi. My father name is Kishore. My sister name is Pragnika. Now I am going to tell fourth chapter. Om Shri Paramatmane Namaha. अथ चतुर्थोऽध्यायः ज्ञानकर्मसन्न्यासयोगः। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वान् मनवे प्राह मनुरिक्ष्वा कवे ब्रवीत् एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकाले नेह महता योगो नष्टः परन्तपा स एवायं मया तेऽत्या योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं हेतदुत्तमम् अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतत् विजानीयाम् त्वमादौ प्रोक्तवानिति श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययम् అవునా विवस्वान् मनवे प्राह బహూని మే వ్యతీతాని బహూని మే వ్యతీతాని बहूनि मे व्यतीतानि जन्मानि परन्तप मायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थाय साधूनां विनाशाय च दुष्कृतं धर्म कर्म च मे मम वर्तमान वर्तन्ते मनुष्याः पार्थ सर्वशः उत्सीदेयुर्मे काङ्क्षन्तः कर्मणां सिद्धिं जिचिन्तायः देवताः क्षिप्रं विमानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मे विद्यकर्ता अव्ययं न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इमां योऽभिजानाति कर्मभिर्न सज्जते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः पुरकर्मैव तं किं कर्म किं कर्वेति कवयोऽप्यत्र मोहिताः कर्म प्रवक्ष्यामि ज्ञात्वा मोक्षशेषु कर्मणो ह्यपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यकर्म यः पश्येत कर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्मकृत यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानानि दग्धकर्माणं तमाहुः पण्डितं बुधाः त्यक्त्वा कर्मफलासङ्गं निश्चिततृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीदितचित्तात्मा चित्ता सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टः द्वन्द्वातीतविमत्सरः समसिद्धौ च कृत्वापि न निबध्यते గత సంగస్య संगस्य मुक्तस्य ज्ञानावस्थितचेतसः अज्ञानाच्छेदतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैवतेन गन्तव्यं ब्रह्मकर्म समाधिनां दैवमेवापरे यज्ञेनैवोपजुह्वति యోగినః పర్యుపాసతే యోగినః పర్యుపాసతే బ్రహ్మాజ్ఞా योगिनः योगिनः पर्युपासते यज्ञाय चरतः कर्म समग्रं బ్రహ్మాజ్ఞ प्रविलीयते పరే ब्रह्मार्पणं ఇంద్ర ब्रह्म బ్రహ్మాజ్ఞావపరే యజ్ఞం యజ్ఞేనైవోపజుహ్వతి శ్రోత్ర ब्रह्मज्ञानपर्यन्तं यज्ञेनैवोपजुह्वति श्रोत्रादीनीन्द्रियाण्ये संयमाग्निषु जुह्वति शब्दादीन्विषयाणन्ये इन्द्रियाग्निषु जुह्वति तद् సర్వ సర్వాణీంద్రియ सर्वाणीन्द्रियकर्माणि प्राणकर्माणि सर्वाणि इन्द्रियकर्माणि कृत्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणां प्राणेषु जुह्वति सर्वेऽप्येते यज्ञविदः यज्ञक्षपितकल्मषाः
यज्ञशिष्टामृतभुजः यज्ञशिष्टामृतभुजः यान्ति ब्रह्म सनातनं नायं लोकोऽस्ति न परः न सुखं संशयात्मनः नायं लोको योगसंन्यस्तकर्म नायं लोको नायं नायं यो लोकोऽस्त्य नायं लोकोऽस्ति न परः न सुखं नायं संशयात्मनः लोकोऽस्त्य यज्ञस्य नाना लोकोऽस्ति यज्ञस्य कुतोऽन्यः कुरु सत्तमा एवं बहुविधा यज्ञाः वितता ब्रह्मणो मुखे कर्मजान् विद्धि तान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रद्धावान् लभते ज्ञानं नाट् तत्परः स श्रद्धावान् यतेन्द्रियः what did I say not श्रद्धावान् श्रेयान् श्रेयान् द्रव्यमया श्रेयान् स्वधर्मोऽभिगुणः श्रेयान् द्रव्यमया श्रेयान् द्रव्यमया जज्ञात् ज्ञानयज्ञः परन्तप सर्व कर्माखिलम् श्रेयान् द्रव्यमया ज्ञानयज्ञः ज्ञानयज्ञः परन्तप सर्वज्ञानप्लवेनैव वृजिनं सर्वं सन्तरिष्यसि कर्माखिलम् एतैतांसि समिद्धो सर्वं कर्माखिलं पार्थ वृजिनं सन्तरिष्यसि ज्ञाने एतैतांसि परिसमाप्यते समिद्धो ज्ञाने ज्ञाने परिसमाप्यते परिसमाप्यते हम्म तद्विद्धि प्रणिपातेन परिप्रश्नेय सेवया उपदेशन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतानि शेषेण द्रक्ष्यस्यात्मन्यतो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यतैथांसि समिद्धोऽग्निः भस्मसात् कुरुते तथा कुरुते ज्ञानाग्निः अर्जुन सर्वकर्माणि कुरुते अर्जुन भस्म कुरुते ज्ञानाग्नि सर्वत्र ज्ञानाग्निकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रेयान् श्रद्धवान् द्रव्य श्रद्धावान् लभते ज्ञानं तत्परस्य यतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अग्निश्चाश्रद्धदानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परः न सुखं संशयात्मनः योगसन्न्यस्त योगसंन्यस्तकर्माणं ज्ञानसञ्छिन्नसंशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतं हृत्स्थं ज्ञानासिनात्मनः चित्वैनं संशयं योगम् आतिष्ठोत्तिष्ठ भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः సర్వధర్మ వచ్చా సరే రాని శ్లోకాస్ తొందర పడకూడదు ఓకే వాట్ ఎవర్ టిప్స్ ఐ గేవ్ యూ హ్యావ్ టు రీకాల్ అండ్ సే ఓకే నాన్న వెరీ గుడ్ చాలా బాగా చెప్పారు నెక్స్ట్ టెస్ట్ హింట్స్ లేకుండా చెప్పాలి చాప్టర్ 5 ఓకే Okay. గుడ్ వెరీ గుడ్ జై గురుదత్త వెయిట్ అంటిల్ రికార్డింగ్ స్టాప్స్